गणेशपुराणम् उपासनाखण्ड पंचषष्टितमोऽध्यायः। राजा जनकस्य सत्त्वहरणम्। कौण्डिन्य उवाच। कस्मिंश्चित् समये देवी सुखासीनं गजाननं नारदो मुनिरभ्यागात् द्रष्टुं तं बहुवासरैः। साष्टाङ्गप्रणिपत्यैनं प्राहनः सार्थकं जनुः यत्पुण्यं निचयैर्जातं दर्शनं ते गजानन। इत्युक्त्वा स्वाञ्जलिं बद्ध्वा तस्थौ तत्पुरतो मुनिः धृत्वा करेण तत्पाणिम् उपवेशयदासने। गजाननो महाभागो महाभागं महामुनिम् नारदो भगवांस्तेन सन्तुष्टो मुनिपुङ्गवः। उवाच तं गणाधीशम् आश्चर्यं हृदि मेऽस्ति यत् तन्निवेदितो मायातो नत्वा त्वां पुनराव्रजे। गजानन उवाच। किमाश्चर्यं त्वया दृष्टं हृदि किं तेऽभिवर्तते वद सर्वं विशेषेण ततो व्रज निजाश्रमम्। नारद उवाच। मैथिले विषये देव जनको राजसत्तमः अतिमानीवधान्यश्च वेदाङ्गपारगः अन्नदानरतो नित्यं ब्राह्मणान् पूजयत्यसो नानालङ्कारवासोभिर्दक्षिणाभिरनेकशः। दीनान्धकृपणेभ्यश्च बहुद्रव्यं ददात्यसो याचकैर्याच्यते यद्यत् तत्तेन प्रदीयते। तथापि न व्ययं याति द्रव्यं तस्य महात्मनः गजाननस्य सन्तुष्ट्या द्रव्यं तद्वर्धते नु किम्। इत्याश्चर्यं महद्द्रष्टुं प्रयातस्तद्गृहानहम्। ब्रह्मज्ञानाभिमानेन उपहासं ममाकरोत्। अहं च तमोवाचेत्थं धन्योऽसि नृपसत्तम चिन्तितं तेऽपि भक्त्यायं प्रयच्छति गजाननः। गर्वादुवाचेत्थम् अहमीशो जगत्त्रये अहं दाता च भोक्ता च पाता दापयिता तथा मत्स्वरूपं विना नान्यत् विद्यते भुवनत्रये कर्ता च कारणं चाहं कारणं मुनिसत्तमा। नारद उवाच। इति तद्वचनं श्रुत्वा क्रोधेनाहं जगादतम्। ईश्वरा जगतः कर्ता नान्यः कश्चन विद्यते। त्वं तु धर्ममिमं राजन् दम्भेनैव करोषि किं दर्शयिष्ये साक्ष्यमस्ये स्वल्पकालेन तेन घ। इत्युक्त्वा तमाहं यातस्त्वदन्तिकमिभानन। कौण्डिन्य उवाच। आकर्ण्येत्थं मुनेर्वाक्यं पूजयामास तं विभुः अर्घ्यादिभिरलङ्कारैर्दिव्यैः पुष्पैः सचन्दनैः। मुनिराज्ञां प्रहृह्यैव वैकुण्ठे विष्णुमभ्यगात्। गजाननोऽपि मिथिलां राजभक्तिं परीक्षितं कुत्सितं वेषमादाय सर्वज्ञोऽपि समाययो। अनेकक्षतसंयुक्तं स्रवद्रक्तममङ्गलम् मक्षिकानि च याक्रान्तं हृदयीनमिवातुरम्
गच्छन्तं तादृशं दृष्ट्वा नरा नासानिरोधनं कुर्वन्ति वाससा केचित् ष्ठीवनं च यथा तथा स्खलन् मूर्छन् पतन् गच्छन् अर्भकावली संयुत नृपद्वारं समागम्य द्वारपालानोवाच सः राज्ञै निवेद्य तां दूत अतिथिं मां समापतं ब्राह्मणं क्षुधितं वृद्धम् इच्छाभोजनकाङ्क्षिणं ते तद्वाक्यं तथाचरन् युर्गत्वा तं जनकं नृपं ते तद्वाक्यं तथाचरण्योर्गत्वा तं जनकं नृपम् आनीयतामिति प्राह दूता द्रष्टुं तु कौतुकम् ते दूता प्रापयामासुः कुचैलमलिनं नृपं ददर्श दूरा जनको कम्पन्तं मक्षिकावृतम् अश्रुस्रवन्तं वृद्धं तं ब्राह्मणं श्रमवारिणम् तर्कयामास जनक ईश्वरोपधृङ्नु किं चलितुं मां समायातो यदि पुण्यं भवेन्मम समाधास्ये मनोह्यस्य भविष्यं नान्यथा भवेत् इत्येवं चिन्तयत्येव जनके नृप सत्तमे प्रवेशितो द्वारपालैर्ब्राह्मणपर्यदृश्यत ब्राह्मणोवाच चन्द्रांशोधवलां कीर्तिं श्रुत्वा तेऽहं समागतः देहि मे भोजनं राजन् क्षुधितस्य चिराद्भृशम् मम तृप्तिर्भवेद्याये तावदन्नं प्रदीयताम् तव क्रतुशतं पुण्यं भविष्यति नरेश्वर कौण्डिन्योवाच इति वाचं निशम्यासो गृहमध्ये निनायतं सम्पूज्य विधिवच्चैनं स्वाद्वन्नमुपवेशयत् तद्दत्तं पुरतस्तस्य बभक्ष तत्क्षणेन सह असंख्यातेषु पात्रेषु पङ्क्तुं क्षिप्तसुतण्डुलाः दीयते पुरतस्तस्य यस्सिद्धश्चोदनोऽभवत् स भक्ष्यति सर्वं तं ततो उच्चे जनो नृपम् राक्षसोऽयं भवेत् प्रायः किमर्थं दीयते बहु राक्षसेभ्यः प्रदानेन न किञ्चित् पुण्यमाप्यते केचित् उच्चस्त्रिभुवने भक्षितेऽप्यस्य नो भवेत् तृप्तिपरमिका राजन् धान्यमस्मै प्रदीयताम् ततो धान्यानि सर्वाणि गृहे भूमौ स्थितानि च आनीय चिक्षिपुस्तस्य पुरग्रामगतानि च पुंसोऽस्य द्विजरूपस्य सर्वभक्षस्य चातिथे न तृप्तिम् अगमत्सोत भक्षितेषु च तेषु च ततो दूता नृपं प्रोच्युर्धान्यं क्वापि न लभ्यते इति दूतवच श्रुत्वा जनकेऽधोमुखे स्थिते स्वस्तीत्युक्त्वा गमद्विप्रो न तृप्तोऽसौ गृहं गृहं दीयतामन्नमित्याह ते जनास्तं जगुस्तदा सर्वेषां गृहगं धान्यं सर्वं राज्ञा समाहृतं जग्धं त्वयाखिलं ब्राह्मन् गम्यतां यत्र ते रुचिः द्विज उवाच कीर्तिरस्य श्रुतान् लोकान् न दाता जनकात्परः तृप्तिकामसमायातो ह्यतप्तोऽहं कथं व्रजे
तूष्णीं भूतेषु लोकेषु भभ्रमन् स ददर्शः विरोचनात् त्रिशिरसोर्मन्दिरं द्विजयोर्वरम् तन्मध्यं प्राविशत्सो हि गृहस्वामीव सत्तया सर्वोपस्काररहितं धातुपात्रविवर्जितं सर्वोपस्काररहितं धातुपात्रविवर्जितम् इति श्रीगणेशपुराण उपासनाखण्डे 65तमोऽध्यायः।